द्वात्रिंशत्सर्गः कुशनाभकन्योपाख्यानम् ब्रह्मयोनिर्महानासीत् कुशो नाम महातपाः अक्लिष्टव्रतधर्मज्ञः सज्जनप्रतिपूजकः समहात्मा कुलीनायां युक्तायां सुगुणोल्बणान् वैदर्भ्यां जनयामास चतुरस्सदृशान् सुतान् कुशाम्बं कुशनाभं च अधूर्तरजसं वसुं दीप्तियुक्तान् महोत्साहान् क्षत्रधर्मचिकीर्षया तानुवाच कुशपुत्रान् धर्मिष्ठान् सत्यवादिनः क्रियतां पालनं पुत्राः धर्मं प्राप्स्यत पुष्कलं कुशस्य वचनं श्रुत्वा चत्वारो लोकसम्मताः निवेशं चक्रिरे सर्वे पुराणां नृवरास्तदा कुशाम्बस्तु महातेजाः कौशाम्बीमकरोत्पुरीं कुशनाभस्तु धर्मात्मा पुरं चक्रे महोदयम् अधूर्तरजसो राम धर्मारण्यं महीपतिः चक्रे पुरवरं राजा वसुश्चक्रे गिरिव्रजम् एषा वसुमती राम वसोस्तस्य महात्मनः एते शैलवरा पञ्च प्रकाशन्ते समन्ततः सुमागधीनदीपुण्या मगधा विश्रुताययौ पञ्चानां शैलमुख्यानां मध्ये मालेव शोभते सैषा हि मागधी राम वसोस्तस्य महात्मनः पूर्वाभिचरिता राम सुक्षेत्रा सस्य मालिनी कुशनाभस्तु राजर्षिः कन्याशतमनुत्तमं जनयामास धर्मात्मा घृताच्यां रघुनन्दन तास्तु यौवनशालिन्यो रूपवत्यस्वलङ्कृताः उद्यानभूमिमागम्य प्रावृषीवशतह्रदाः गायन्त्यो नृत्यमानाश्च वादयन्त्यश्च सर्वशः आमोदं परमं जग्मुः वराभरणभूषिताः अथ ताश्चारु सर्वाङ्ग्यो रूपेण प्रतिमा भुवि उद्यानमध्ये शोभन्ते तारा इव घनान्तरे ता सर्वगुणसम्पन्नाः रूपयौवनसंयुताः दृष्ट्वा सर्वात्मको वायुः इदं वचनमब्रवीत् अहं वक्कामये सर्वाः भार्या मम भविष्यथ मानुषस्त्यज्यतां भावो दीर्घमायुरवाप्स्यथ चलं हि यौवनं नित्यं मानुषेषु विशेषतः अक्षय्यं यौवनं प्राप्ताः अमर्यश्च भविष्यते तस्य तद्वचनं श्रुत्वा वायोरक्लिष्टकर्मणः अपहास्य ततो वाक्यं कन्याशतमथा ब्रवीत् अन्तश्चरसि भूतानां सर्वेषां त्वं सुरोत्तमः प्रभावज्ञाश्च ते सर्वाः किमस्मानवमन्यसे कुशनाभसुता सर्वाः समर्थास्त्वां सुरोत्तम स्थानाच्यावयितुं देवं रक्षामस्तु तपो वयं मा भूत्सकालो दुर्मेधः पितरं सत्यवादिनम् नावमन्यस्वधर्मेण स्वयं वरमुपास्महे पिता हि प्रभुरस्माकं दैवतं परमं च नः यस्य नो दास्यति पिता स नो भर्ता भविष्यति तासां तद्वचनं श्रुत्वा वायुः परमकोपनः प्रविश्य सर्वगात्राणि बभञ्ज भगवान् प्रभुः
ताकन्या वायुना भग्नाः विविशुर्नृपतेर्गृहम् प्रापतन् भुवि सम्भ्रान्ताः सलज्जा साश्रुलोचनाः सचता दयिता दीनाः कन्या परमशोभनाः दृष्ट्वा भग्नास्तदा राजा सम्भ्रान्त इदमब्रवीत् किमिदं कथ्यतां पुत्रः को धर्ममवमन्यते कुब्जा केन कृता सर्वाः वेष्टन्त्यो नाभिभाषत श्रोतुमिच्छामि तत्पुत्र्यो यस्येदं कर्म गर्हितम् एवं राजा विनिश्वस्य समाधिं सन्दधे ततः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे कुशनाभकन्योपाख्यानं नाम द्वात्रिंशत् सर्गः।